शताष्टकयुतायुता द्वितयमीश भूमि द्वि... भृताम् द्वितयमीश द्वितयमीश भूमिभृताम् अनाध शरणायते कमपि अनाध शरणायते कमपि पूरुषं प्राहिणोत् पूरुषं प्राहिणोतु अयाचतस अयाचतसा मागधक्षपणमेव किं भूयसा माघक्ष मागदक्षपणमेव किं भूयसा ततो मगध मगध भूभृता चिरनिरोध संक्लेशितं शता शकयुतायुत द्वितयमेश भूमिवृताम् अनाथ शरणायते कमपि पूरुषं प्राहिणोत् अयाचतसमागधक्षपणमेव किं भूयसा यिया सुरभिमागधम् तदनु नारदोदीरितात् तदनु नारदोदीरितात् युधिष्ठिरमखोद्य युधिष्ठिरमखोद्य यमादुभयकार्यपर्याकुलः यमादुभयकार्यपर्याकुलः विरुद्धजयिनोध्वरात् निरुद्धजयिनोध्वराद् विरुद्धजयिनोध्वरात् विरुद्ध जै जयिनोद्वराधु उभयसिद्धि ऋद्युद्धवे उभयसिद्धि ऋद्युद्धरे ऋद्धवे शं सुशिनिजैः समं शशं सुषि निजैः समं पुरमियेथ योधिष्ठिरे योधिष्ठिरी सुरमभिमागधम् तदनु नारदो लिरितात् युधिष्ठिरमकोद्यमादुभयकार्य पर्याकुलः विरुद्ध जयिनोध्वरादुभय सिद्धिरित्युद्धरे शं समम् पुरमि ये धिष्ठिरेम् अशेष दयितायुते अयशेष त्वयि समागते धर्मजो त्वयि समागते धर्मजो विजित्य सहजैर्महीम विजि त्यसहजैर्महीमो भवदपाङ्ग भवदपाङ्गमां श्रियं निरुपमां वहन्नः भक्तदासायितं वहन्नः भक्तदासायितम् भवन्तमयि मा गधे भवन्तमयि मा गधे प्रहितवान् सभि मार्जुनम् प्रहितवान् सभि मार्जुनम् अशेष त्वयि स धर्मजो विजित्य सहजैर्महीं भवदपाङ्गसंवर्धितैः श्रियं निरुपमां विवाहन्नः भक्तदासायितं भवन्तमयि मागधे। प्रहितवान् प्रहितवान् सभिमार्जुनम् गिरिव्रजपुरं गतास्तदनु गिरिव्रजपुरं गतास्तदनु देवयूयं त्रयो देवयूयं त्रयो यया च समरोत्सवम् यया च समरोत्सवम् द्विजमिषेण तं मागधम् द्विजमि द्विजमिषेण तं मागधम् अपूर्णसुकृतं त्वमुम् अपूर्णसुकृतं त्वमुं पवनजेन सङ्ग्रामयन् पवनजेन सङ्ग्रामयन् निरीक्ष सहजिष्णुना निरीक्ष सहजिष्णुना त्वमपि राजयुद्ध्वा स्थितः त्वमपि राजयुध्वास्तितः गिरिव्रजपुरं गतास्तदनुदेव यूयं त्रयो यया च समरोत्सवं बिजमिषेण तमागतम् अपूर्णसुकृतं त्वमुं पवनजेन सङ्ग्रामयन् निरीक्ष सह जिष्णुना त्वमपि राजयुध्या स्थितः अशान्तसमरोद्धतम् अशान्तसमरोद्धम् विटपपाटनासंज्ञया विटप पाटना पाटनासंज्ञया निपात्यजर सम् निपात्यजर सम् पवनजेन निष्पाटितम् पवनजेन निष्पाटितम् विमुच्य नृपतीन्मुदा विमुच्य नृपतीन्मुदा समनुगृह्य भक्तिं परां समनुगृह्य भक्तिं परां दिदे सिधृहान् दि दिदे च धर्मगुप्त्यै भुवः धर्मगुप्त्यै भुवः अशान्त समरोद्धतं पीठपपाटनासंज्ञया निपात्य जरसुतम् पवनजेन निष्पाटितम् विमोच्य नृपतिर्मुदा समनुगृह्य भक्तिं पराम् दिदेशि धगद स्पृहानपि च धर्मगुप्त्यै भुवः पृचकृषि युधिष्ठिरे पृचकृषि युधिष्ठिरे तदनुराजसूयाध्वरम् तदनु राजसूयाध्वरम् प्रसन्नभृतकी भृतकी प्रसन्नभृतकी प्रसन्न भवतु प्रसन्न सकलराजक व्याकुलम् सकलराजक व्याकुलम् त्वमप्ययि जगत् पते त्वमप्ययि जगत्पते द्विजपदा वने जादिकम् द्विजवने जादिकम् चकर्थ किमु कथ्यते चकर्थ किं कथ्यते नृपवरस्य भाग्यो नतिः नृपवरस्य भाग्यो प्रचक्रुषि युधिष्ठिरे तदनु राजसूयाध्वरम् प्रसन्नभृतकीभवत् सकलराजगव्याकुलम् त्वमप्ययि जगत्पते द्विज जादिकम् च कर्थ किमुध्यते नृपवरस्य भाग्योन्नतिः ततः ततस्य वनकर्मणि ततः स ततः स प्रवरमग्र्यपूजाविधिम् प्रवरमग्र्यपूजाविधिं विचार्य सः देववागनुगतस्य विचार्य सः देवन् वागनुगतस्स धर्मात्मजः धर्मात्मजः व्यधत्त भवते मुदा व्यधत् भवते मुदा सदसि विश्वभूतात्मने सदसि विश्वभूतात्मने तदा ससुरमानुषम् तदा ससुरमानुषम् भुवनमेव तृप्तिं दधौ भुवनमेव तृप्तिं दधौ ततः स वनकर्मणि प्रवरमग्र्यपूजा विधिं विचार्य सहदेव वागनुगतः स धर्मात्मजः व्यधत्त भवते मुदा सदसि विश्वभूतात्मने तदा स भुवनमेव तृप्तिं दधौ ततः सपदि चेदीपो ततः सप्पदि चेदिपो मुनिनृपेषु तिष्ठस्वः मुनिस्ृपेष्टु नृपेषु मुनिनृपेषु तिष्ठ सभाजयति को जडः सभाजयति को जडः पशुपदुर्दुरूढं वटुं पशुपदुधुरूढं वटुम् इति त्वयि सदुर्वचो इति त्वयि स दुर्वचो वितति मुध्वमन्नासनात् वितति मुध्वमन्नासनात् उदा पतदुदायुधः समपतन्नमुं पाण्डवाः समपतन् समपतनं पाण्डवाः ततः सपदि चेदिपो मुनि नृपेषु तिष्ठो सभाजयति को जडः पशुपदुर्दुरूढं वटु इति त्वयि वितति मुद्वमन्नासनात् उदापतदुदायुधः पतदुदायुधः समपतन्नमु पाण्डवाः निवार्य निजपक्षगानभिमुखस्य निवार्य निजपक्षगानभिमुख्य मुखस्य विद्वेषिणः विद्वेषिणः त्वमेव जहृषे शिरो त्वमेव जहृषे शिरो धनुज स्वारिणा धनुजदारिणा स्वारिणा जनुस्त्रितय जनुस्रितय लब्धया सतत चिन्तया शुद्धीः सतत चिन्तया शुद्धीः त्वया स परमेकता मधृता त्वया सा परमेकता ृता योगिनां दुर्लभाम् योगिनां दुर्लभाम् निवार्य निजपक्षगानभिमुखस्य विद्वेषिणः त्वमेव जगृषे शिरो धनुज दारिणा स्वारिणा जनुस्रितय लब्धया सततचिन्तया शुद्धी त्वया स परमेकदा मधृतयोगिनां दुर्लभां ततः सुमहिते त्वया ततसु महिते त्वया क्रतुवरे निरूढे जनो क्रतुवरे निरूढे जनो ययौ जयति धर्मजो ययै ययौ जयति धर्मजो जयति कृष्ण इत्यालपन् जयति कृष्ण इत्यालपन् खल सतु सुयोधनो कलहसतु दुर्यो सुयोधनो धुतमना सपत्नश्रिया धृतमना सपत्नश्रिया मयार्पितसभामुखे मयार्पितसभामुखे स्थल जलभ्रमाद ततस्तु त्वया क्रतुवरे निरूढे जनो ययौ जयति धर्मजो जयति कृष्ण इत्यालपन् खल स तु सुयोधनो धुतमना सपत्नश्रिया मयार्पित सभामुके स्थलजलभ्रमाद तदा तदा हसितमुत्थितम् द्रुपदनन्दना भी भीमयोः द्रुपदनन्दना भीमयोः अपाङ्गकलया विभो अपाङ्गकलया विभो किमपि तावदु किमपि तावदु जृम्भयन् धरा भर निराकृतौ धराभर निराकृतौ सपदि नाम बीजं वपन् सपदि नाम बीजं वसन् वपन् वपन् जनार्दन मरुत्पुरी निलय जनार्दन निलय पाहि मामामयात् पाहि मा तदा हसितमुद्धितं ध्रुपदनन्दना अपाङ्गकलया विभो किमपि तावदु धराभर निराकृतौ सपदि नाम बीजं ಜನಾರ್ದನ ಮರುತ್ಪುರಿ ಮರುತ್ ಪುರಿ ನಿಲಯ ಪಾಯಿ ಮಾಮು ಯುಧಿಷ್ಠಿರೂನು ಎಂಬುದು ದಶಕಮ ಸಮಾಪ್ತಮ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಶ್ರೀಮನ್ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ Hari hi wo